नमः। जले ज्वाला थले ज्वाला ज्वाला पर्वतमस्तके त्रैलोक्यव्यापिनी ज्वाला ज्वाला देवी नमोस्तुते। ज्वालामालिन्यै नमः। रत्नेश्वर्यै नमः। ज्वालाकरालमध्ये भद्रकाल्यै नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं श्रीसत्यनारायणाय नमः। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। दक्षिणेश्वराय कालबजरंगाय सत्यमारुतये नमः। नर्मदायै नमः। प्रातर् नर्मदायै नमो निशि। नमस्ते नर्मदे देवी त्राहि मां भवसागरात्। त्रिगुणात्मकायै जगदम्बिकायै पराम्बिकायै आद्यशक्ति आधारशक्त्यै भुवनेश्वर्यै भगवती श्रीराजराजेश्वर्यै श्रीमां नर्मदा देव्यै नमः। श्रीमां नर्मदा तीर्थदेव्यै नमः। श्रीमां नर्मदा तीर्थक्षेत्रदेव्यै नमः। अक्षत पुष्प अर्पित करेंगे, भाव से पूजन करें। जल गंध अक्षत पुष्प धूप दीप नैवेद्य आदि अर्पित करें। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं भावस्वं पुरुषानहम् अश्वपूर्वामृतमद्यां हस्तिनादप्रमोदिनीं श्रियं देवी मुह्वये श्रीर्मा देवी जुसुतां कांशोस्मितां हिरण्यप्राकारा आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये। अलक्ष्मीर्वेनश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायास्य बाह्या लक्ष्मीः उपैतु मां देवशखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युतपिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं शाशरवां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहो बह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि च कलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्षं च श्रीकामः सततं जपेत् शरणागतदीनार्तो परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते
नर्मदायै नमः प्रातर् नर्मदायै नमो निशि नमस्ते नर्मदे देवी त्राहि मां भवसागरात् त्रिगुणात्मकायै जगदम्बिकायै परम्बिकायै आद्यशक्त्यै आधारशक्त्यै सत्यमूर्त्यै